ओम श्री गणेशाय नमः। श्री शिव महापुराणे सप्तम्यां वायव्य संहितायां पूर्वभागे अथ द्वाविंशोऽध्यायः। वायुरुवाच तस्मिन् त्वत्सरे व्योमिन समाविर्भवद्रथः सहस्रसूर्यः शङ्काक्षारुचिरवृषध्वज अक्षरत्नदयोदारो रथचक्रचतुष्टय सञ्चितानेक दिव्यास्त्रशस्त्ररत्नपरिष्कृत तस्यापि रथभर्यस्यासीतस् एव हि सारथी यक्षैव त्रैपुरे युधे पूर्वं शार्वरथे स्थितः स त्वं रथवरं ब्रह्मा शासनादेव शूलिना हरे समीपमानीय कृताञ्जलिर्भाषत भगवन् भद्रांग भगवन्ना निन्दुभूषण आज्ञाप्यात् वीरसत्त्वां रथमारोढुमव्यय रैभ्याश्रमस्तीपस्थस्त्रयम्बको अम्बिक्या सह सम्पश्यते महाभावो दुःसहं ते पराक्रमम् तस्य तद्वचनं श्रुत्वा स वीरो गन्कुञ्जर अरूरोह रथं दिव्यं नुग्रह पितामहं तथा रथवरे तस्मिन् स्थिते ब्राह्मणी सारथो भद्रस्य वृवृधे लक्ष्मी रुद्रस्येव पुरादिशा ततं शङ्खवरं दीप्तं पूर्णचन्द्रं समं प्रभं प्रथमो वदने कृत्वा भानुकम्पो महाबला तस्य शङ्खस्य तं नादं भिन्नसागरसन्निभं श्रुत्वा भेन देवाना जज्वाला जठरानला यक्षविद्याधरा इन्द्रे सिद्धैर्युद्धतितृक्षुभिः क्षणेन निबिडीभूतासाकाश विवरादिश तथा शङ्क्रेण चापाकान्तस नारायण नीरद भानुवर्षेण तुतोद गन्धो वृषम त्वं दृष्ट्वा विष्णुमायान्तं शतधा भानुवर्षिणं स चाददे धनुर्जयत्रं भद्रो बाणसहस्रमो समादाय च तद्दिव्यं धनुसमरभैरवं शनैर्विस्फारयामास्मेरुं धनुरिवेश्वर तस्य विस्फार्यमानस्य धनुषो भून्महास्वना तेन स्वनेन महता पृथ्वीं समकम्पयत् तथा शर्वरं घोरं दीप्तमाशीविशोपमं जघ्रागन्पा श्रीमान् स्वयमुग्र पराक्रमा वनोद्वारे भुजो भास्य तूनिवद्न सङ्गत प्रत्यदृश्यत वल्मीकं विवेक्षुरिपन्नका समुदधृतकरे तस्य तत्क्षणं रुरुचेशरा महाभुजङ्ग सन्दष्टो यथा बालभुजङ्गमा शरेण घन्न तीव्रेण भद्ररुद्र पराक्रम विव्याध कुपितो गाढं ललाटे विष्णुमव्ययं ललाटे बिहतो विष्णु पूर्वमेवावमानिता चुकोपगन्पेन्द्राय मृगेन्द्रायेव गोवृष तत्सत्वश्निकल्पेन क्रूरास्येन महेशुना विव्याध गणराजस्य भुजे भुजगसन्निभे स्वपीतस्य भुजे भूय सूर्यायुक्तसम्प्रभम् विसर्ज शरं वेगादीर्भद्रो महाबला स च विष्णु पुनर्भद्रं भद्रो विष्णुं तथा पुनः स च तं च स विप्रा शरैस्तावनुजघ्नतु तयोः परस्परं वेगाच्छरानाशु विमुच्यतो द्वयोः द्युतं तोमलं रोमहर्षणं तद्दृष्ट्वा तुमुलं युद्धं तयोरेव परस्परं हाहाकारो महानासीदाकाशे खेचरेरिता तत्सत्त्वं
नन्तुण्डेन शरेणादित्य वर्चसा विव्याध सुदृढं भद्रं विष्णुर्महति वक्षसि सतूति प्रपातेन शरेण दृढमाहता महतीन्द्रुजमासाध्य निपात विमोहिता पुनाक्षरणादिबोधाय लब्धसंज्ञस्तदा हरि सर्वाण्यपि च दिव्या श्रान्यथेन प्रत्यवासृजत् स च धनुर्मुक्तान् सर्वान् सर्वच्मुपति सहसा वारयामास घोरे प्रतिशरेशरान् ततो विष्णु स्वमानाकबाणमव्याहतं क्वचित् ससर्ज क्रोधरक्ताक्षस्तमुद्दिश्य गणेश्वरं तं बाणं बाणवर्येण भद्रभद्राभयेन तु अप्राप्तमेव भगवान् चेदच्छतदापति तथेकेनेषु नाशार्गं दवाभ्यां पक्षो गुरुत्तमता निमेषादेव चिच्छेद तदुत्तमेवाभवत् ततो योगबलादिष्णुर्देहदेव्यानस्सुदारुणान् शङ्खचक्रगदाहस्तान् विससर्ज सहस्रश सर्वास्तानक्षन्मात्रेण त्रयपुराणि शङ्करा निर्ददाः महाबाहुर्नेत्रसृष्टेन वाहिना तथा कृततरो विष्णुष्क्रमुद्यमे सत्वरा तस्मिन् वीरे समुत्सृष्टुं तदानीमुद्यतोऽभवत् त्वं दृष्ट्वा चक्रमुद्यम्य पुरता समुपस्थितं समयन्निव व्यष्टं भयदयत्नत सतिम्भताङ्गस्तु तच्चक्रं घोरं प्रतिम कवचित् इच्छन्नपि समुत्सृष्टो न विष्णुर्भवत्तक्षं क्षस्मिन्वैकमुद्धृत्य बाहुचक्रसमन्वितम् अतिष्दल्सो भूत्वा पाषाण्येव निक्षला विशरीरोऽयथा जीवो भृङ्गवो वा यथा वृषा विद्रक्षक्ष यथा सिंहस्तथा विष्णुर्वस्थिता तं दृष्ट्वा दुदर्शापनं विष्णुमिन्द्रादये सुरा समुत्नदा गणेन्द्रेण मृगेन्द्रेणेव गोवृषा प्रगृहीतायुधायोद्धुं क्रुद्रा समुपस्थिते तान् दृष्ट्वा समरे भद्राश्रुदानिव हरिर्मर्कान् साक्षादृततनुर्वीरो वरवीरगणावृता अट्ठासेन घोरेण व्यष्टम्भेदनिन्दित तथा शतमत्स्यापि स्वजो दक्षिणाकरा सीसृक्षोरेव उद्व्रजं चित्रीकृत इवाभवत् अन्येषामपि सर्वेषां सरक्ता अपि बाहवा अलसानामिवारम्भास्तादृश प्रतियान्तयुत् एवं भगवता तेन व्यहताशेषवैभवात् अम्रासम्रे तस्य पुरतास्थातु मक्षमा स्तब्धधैर्वयोवैरेर्दुद्रुभर्यविह्वला स्थितं न चक्रिरे युधे वीरतेजो भयाकुला विद्रुतान् सिद्धक्षान् वीरान् वीरभद्रो महाभुजा दिव्ययाध निशीतैर्बाणैर्मेरघो वर्षिरीवाचलान् बहवस्तस्य वीरस्य बाहव परिगोपमा शस्त्रचक्राशिरे दीप्ते सागिनेज्वला इवोरगा अस्त्रशस्त्रान् यनेकानि स वीरो विसृजन् बभो विसृजन् सर्वभूतानि यथादौ वीक्ष्य सम्भवा यथा रश्मिभिरादित्य प्रच्छादयति मेदिनां तथा वीरक्षणादेव शरे प्राच्छादये दृशा खमण्डले गणेन्द्रस्य शराकनकभूषिता उत्पतन्तस्तद्विदुर्पेरुमानपदं ययु महान्तस्ते सुरगणानां मण्डुकानि प्राणिर्योजयामासु पपुक्षरुधिरासवं निकृतबाहव केचिल्लूनवरानना
पाक्षरे विद्धारिता केचिनिपेतुर्मरा भुवि विशिखो न मथितैर्गात्रे बहुभिषिच्छन् सन्धिभिः विवर्तनयना केचिन्पेतुर्भूतले मृता गां प्रवेष्टुमिवेच्छन् खं गन्तुमिवलिप्सव अलब्धा तमनिरोधाना व्यलीयन्त परस्परं भूमौ केचित्प्रविविशु पर्वताना गुहापरे अप्रिजग्मुराकाशं परे च विक्षुर्जलं तथा सञ्छिन्न सर्वाङ्गे स वीरस्त्रीदशैर्बभो परिग्रस्त प्रजावर्गो भगवानेव भैरव दग्धधत्रिपुरसंव्यूहस्त्रिपुरारि यथाभवत् एवं देव बलं सर्वं दीनविहतः सर्दर्शनं गणेक्षरसमुत्पन्नं कृपणं वपुराददे तदाद्रिदश वीराणां स्त्रीकस्लिवाहिनी राव्रतनदीघोरा प्राणिना वैशंसिनी रुधिरेण परिकीर्णा यज्ञभूमिस्तदा बभो रक्तद्रवर्षनाशयामा हतशुम्भेव कौशिकी यस्मिन् महती संवृते समरे वृक्षदारुणे भयेनेव परित्रस्ता प्रचालवसुन्धरा महोर्मिस्सिल्लवृतक्षुशुभे च महोदधी पेतुक्षोलका महोत्पाता शाखाक्षमुमर्चुद्रुमा अप्रसन्ना दिशा सर्वा पवनक्षा शिवो भवो अहो विद्धि विपर्यसत्त्वक्षमेधोऽयं त्वरा यजमाना स्वयं दक्षो ब्रह्मपुत्र प्रजापति धर्मदय सद्राक्ष रक्षको गुरुर्ध्वज भाङ्गाक्ष प्रतिगृहन्ति साक्षादिन्द्राय सुरा तथापि यजमानस्य यज्ञस्य सहेत्वज सद्य एव शिरश्छेद साधु सम्पद्यते फलं तस्मान्नावेद निर्दिष्टं न चेक्षरबहिष्कृतं नासत्परिगृहीतं च कर्म कुर्यात् तत्कदाचन कृत्वापि सुमहत्पुण्यमिष्ट्वा यक्षतैरपि न तत्फलं वाप्नोति भक्तिहीनो महेश्वर कृत्वापि समुत्पापं भक्तया यजति यशिवं मुच्यते पातके सर्वे न त्रिकार्यविचारणा बहुनात्र किमुक्तेन वृथा दानं वृथा तपः वृथा यज्ञो वृथा होमा शिवनिन्दारतस्य तु तथा स नारायणका सरुद्रा सलोकपाला समरे सुरोगा घनेन्द्र चापच्युत्पान् विद्वा पद्रुवार्गरूढजाभिभूता चेलुकच्चित् केचन शीर्णकेशा सेदु कचित् केचन दीर्घगात्रा केतु कच्चित् केचन भिन्वक्त्रा नेषु कचित् केचन देववीरा केचित् तत्र त्रिदशा विपन्ना विशस्त्र वस्त्राभरणास्त्रशस्त्रा निपेतु रुद्रासिद्धीमुद्रा मदं च दर्पं च बलं च हित्वा समुत्पत्त प्रसिद्धं प्रदृश्यो विक्षपे दक्षाध्वरमक्षतास्तरे बहो गणेशा स गणेश्वराणां मध्ये स्थितसिंहम् इवर्षाणाम् इति श्रीशिवमहापुराणे सप्तम्यां वायव्ये सहितां पूर्वभागे दक्षयज्ञविध्वंसः वर्णनं द्वादशोऽध्यायः अथ त्रयोदशविंशोऽध्यायः वायुर्वाच इति सञ्चिन्भिन्नाकादेव विष्णुपुरोगमा क्षणात् कष्टान् दशामेत्य त्रेषु स्तोका शेषिता त्रसन्तास्तान् सम्रे विरान देवानान्याक्ष वैगना प्रमथा परं रुद्रा वीरभद्र प्रणोदिता प्रग्रहा च यथा दोषं निग्धैरार्य सैदृढे बन्धुपानि पादेषु कन्धरेषु दरेषु च तस्मिन् वस्त्रे ब्रह्मा भद्रमन्त्रेण
द्रजानुतं सारथ्यालब्ध्वात्सल्य प्रार्थयन् प्रणतो ब्रवीत् अलं क्रोधेन भगवन्नष्टाक्षते दिवोकसा प्रसीद क्षम्यतां सर्वं रोमजे स सुव्रत इवं विज्ञापितस्तेन ब्राह्मणा परमेष्टिना शङ्गजगाम सम्प्रीतो गणपस्तस्य गौरवात् दिवाक्षलब्धावसरादेव देवस्य मन्त्रिणा धारयन्तो जनिरीन् मूर्धन्या तुष्टुभुविर्विधे सत्तवे दिवाऊचु नमः शिवाय शान्ताय यज्ञहन्त्रे त्रिशूलिने रुद्रभद्राय रुद्रानापत्य रुद्रभूतये कालागिन् रूपाय कालकामाङ्गहारिणे देवतानां शिरोहन्त्रे दक्षस्य च दुरात्मना संसगार्धस्य पापस्य दक्षस्य किलष्टकर्मणा शासिता समरे वीर त्वया वयं निन्दिता दग्धाक्षामि वयं सर्वे त्वतो भीताक्ष भो प्रभु त्वमेव गतिरस्माकं त्राहि न शरणागतान् वायुर्वाच तुष्टस्तवेवं स्तुतो देवान् विसृजे निगडात्प्रभु आन्यदेव देवस्य समीपं मरानिह दिवोऽपि तत्र भगवान्त अन्तरिक्षे स्थिता प्रभु सग्ना सर्वलोकमहेश्वर त्वं दृष्ट्वा परमेशानं देवविष्णुपुरोगमा गीतापि च भीताक्ष नमक्ष्कृमहेश्वरं दृष्ट्वा तान् मरान्वितान् प्रणतार्तिहरोहरा इत्मान् महादेव प्रहसन्प्रेक्ष पार्वतीम् महादेव उवाच माभीष्ट त्विदशा सर्वे यूयं वै मामका प्रजा अनुग्रहार्थमेवेह धृतो दण्डकृपालुना भवतां निर्जरानाहि क्षान्तोऽस्मा विवर्यतिक्रमा रुदेष्वस्मासु युष्माकं न स्थितिर्न च जीवितं वैर्वाच इत्युक्ता स्त्रीदशा सर्वे शर्विणामित्येजसा सद्यो विगतसन्देहा बुधा मुदा प्रसन्मनसो भूतवानन्दविह्वलमानसा स्तुतिमारेभिरे कर्तुं शङ्करस्य दिवोकसा दिवौचु त्वमेव देवाखिलोकर्ता पाता च हर्ता परमेश्वरोऽसि कविष्णुरुद्राख्यस्वरूपभेदे रजस्तं सत्त्वधृत्तात्वं मूर्ते सर्वमूर्ते नमस्तेस्तु विश्वभावन पावन अमूर्ते भक्तहेतोर्हि गृहीताकृतिसौख्यद चन्द्रगदो हि देवेश कृपातस्तव शङ्कर निमज्जनानृत प्राप सुखं निजाजलि सीमन्तनि हतद्वा त्वपूजनता प्रभो सुभाग्यं तुलं प्राप सोमवारव्रतात्सुतान् श्रीकराय ददो देव स्वीयं पद्मनूत्तमं सुदर्शनम् अक्षरस्तवं नृपमण्डलभीतिता मेदुरं तारयामास सादरं च विनानिधि शारदा विद्वा चक्रे सद्भां कृप्या भवान् भद्रायुष्यो विपत्तिं च विच्छिद्य त्वमदाप्सुखं सौमिनी भगवान् बन्धाद्वे मुक्तभूतः सेवनात् विष्णुरुवाच त्वं शम्भो कहरीक्षाक्ष प्रजासत्वत्मोगुणे कर्तपाता तथा हर्ता जनानुग्रहकाङ्क्षया सर्वगर्वापहारी च सर्वतेजो विलासका सर्वविद्यादिगूढक्ष सर्वानुग्रहकारका त्वत्सर्व च त्वं सर्वं त्वयि सर्वगिरीश्वरा त्राहि त्राहि पुनस्त्राहि कृपां कुरु ममोपरि अथासिन्मन्तरे ब्रह्मा प्रणिपत्य कृताञ्जलि एवं त्वस्वरं प्राप्य वज्ञापायत् शूलिने ब्रह्मोवाच जयदेव महादेव प्रणतातिर्विभञ्जन ईदृशस्व पराधेषु कौन्यस्तत्त्वत् प्रसीदति लब्धात्मानो भविष्यन्ति ये पुराणितो हृदि
प्रत्यापर्ति न कस्य स्यात् प्रश्ने परमेश्वर यदिदं देवदेवानां कृतमन्तुषु दूषणं तदिदं भूषणं मन्ये तम् अङ्गीकारगौरवात् इति विज्ञाप्यमानस्तु ब्राह्मणा परमेष्टिना विलोक्यवदनं देव्या देवदेव स्मयनिवा पुत्रभूतस्य वात्सल्यात् ब्राह्मणपज्जन्मना दिवादीना यथा पूर्वम् अङ्गानि प्रददो प्रभु प्रमथाध्यक्ष या देव्यो दण्डिता देवमातरा तासामपि यथा पूर्वाण्यङ्गानि गिरिशो ददौ दक्षस्य भगवानेव स्वयं ब्रह्मा पितामहः तत्पापानुगुणं चक्रे जरच्छागमुखं सुखं सोऽपि संज्ञाततो लब्ध्वा स दृष्ट्वा जीवितसुधि भीतकृताञ्जलि शम्भो तुष्टाव प्रल्पन् बहु दक्षवाच जय देव जगन्नाथ लोकानुग्रहकारका कृपां कुरु महेशाना अपराधं मे क्षमस्व कर्ता च हर्ता भर्ता च त्वमेव जगतां प्रभु मया ज्ञातं विशेषेण विष्णवादिस्कलेश्वर तव्यैव विततं सर्वं व्याप्तं सृष्टं च नाशितं न हि त्वद्भक्तिका केचित् दिशास्ते च युत्कादये वायुर्वाच तं तथा व्याकुलं भूतं प्रल्प्रपन्दं कृतागसं समयेनेवावदत् प्रेक्ष मा भारती घृणानिधि तथोक्त्वा ब्राह्मणस्तस्य पितुप्रियचिकीर्षया गानपत्यं ततो तस्मै दाक्षयाक्षय ईश्वर ततो ब्रह्मादयो देवा वन्द्यकृताञ्जलि तुष्टुः प्रक्षया वाचा शङ्करं गिरिजाधिपं ब्रह्मदेवोच्चुः जय शङ्कर देवेश दीननाथ महाप्रभु कृपां कुरु महेशानापराधं नो क्षमस्व वे मक्पाल मखाधीश मखविध्वंसकारका कृपां कुरु महेशानापराधं न क्षमस्व वे देवदेव परेशान भक्तप्राण प्रपोषका दुष्टदण्ड प्रदा स्वामिन् कृपां कुरु नमोऽस्तु ते त्वं प्रभो गर्भभर्ता वे दुष्टाना त्वां जानतां रक्षको हि विशेषेण स्थां त्वत् सक्तचेतसाम् अदुत्तं चरितं ते हि निक्षितं कृपया तव सर्वापराध क्षन्तव्यो विभुवो दीनवत्सला वायुर्वाच इति स्तुतो महादेवो ब्रह्मधैर्यमरे प्रभु स भक्तवत्सल स्वामी तुतोष करुणो दधि चकारानुग्रहं तेषां ब्रह्मदीनादिवोकसां तदोगराक्षसुकृत्या शङ्करो दीनवत्सला स च तत्तस्त्रिदशाञ्च शरणागतान् परं कारुणिका परमेश्वर अनुगतस्मितल्लक्षणा गिरा शमित सर्वभयसम्भाषता शिववाच यदि दुर्मार्ग इहाचरितं सुरेभिर्हि नियोगवशादिव यन्त्रिते शरण्येव गतान् नवलोक्य वस्तदखिलं किल विस्मृतमेव न तदेहयोमपि प्रकृतं मन्यस्य विगणय विमर्दं पत्कृपा हरिविरिचि सुरेन्द्रमुखा सुखं व्रजत देवपुरं प्रति सम्प्रति इति सुरान्विताय सुरेक्षो निकृतदक्ष कृत्क्रतु स बीजानुचर सर्परिच्छद तीर्थ इवान् परतो अन्तर्ध्वादर अथ सुरा अपि ते विगतम् यथा कथित भद्र सुभद्र प्रक्रमा सपदीखेन सुखेन यथा सुखं ययुरेण
मुखामध्वन्मुखा इति श्रीशिवमहापुराणे सप्तम्यां वायव्य संहितायां पूर्वभागे गिरीशानुनयोर्नाम त्रियवंशोऽध्यायः।